हरि ओम् नमः सर्वेभ्यः। अद्य श्रीमद्भगवद्गीतायाः प्रथमभागस्य पञ्चमं दिनम् अस्ति। इदानीं द्वितीयः श्लोकः। गीताध्ययनशीलस्य प्राणायामपरस्य च नैव सन्ति हि पापानि पूर्वजन्मकृतानि च। अस्तु, गीताध्ययनशीलस्य प्राणायामपरस्य च पापानि पूर्वजन्म कृतानि च नैव सन्ति इत्येव तत्र अन्वयः। तत्र गीताध्ययनशीलस्य अत्र पुरुषस्य वा मनुष्यस्य वा इति अत्र अध्याहारः भवति, तस्य विशेषणमेव एतत्। अत्र गीतायाः अध्ययनं षष्ठी तत्पुरुषः गीताध्ययनं, गीताध्ययनमेव शीलं यस्य सः गीताध्ययनशीलः, तत्र बहुव्रीहि समासः भवति। अतः अत्र शीलशब्दस्य अर्थः स्वभावः इति अर्थः। इत्युक्ते गीता अध्ययनमेव तस्य स्वभावः। इत्युक्ते यदा कदापि यत्किमपि कर्तुं कार्यं किमपि नास्ति चेत् तस्य कार्यं तु गीताध्ययनमेव तस्य कार्यं। यथा कस्यचित् कार्यं निद्रा स्वभावः एव कस्यचित् भवति। इत्युक्ते यदा यदा समयः भवति, समये प्राप्ते वा अप्राप्ते वा सः निद्रामेव करोति, तथा समये प्राप्ते वा अप्राप्ते वा एषः गीताध्ययनमेव करोति। तादृशः कश्चन गीताध्ययनशीलः इति उच्यते। अत्र शीलः नाम स्वभावः इति अर्थः। गीताध्ययनमेव तस्य नित्यकार्यम् इति तत्र अर्थः। इदानीं प्राणायाम परः, अत्र पुनः प्राणायामः, अत्र प्राणायामः परः यस्य सः इति प्राणायामपरः। अत्र प्राणायामशब्दं जानीमः। अत्र प्राणस्य व्यायामः इति वक्तुं शक्नुमः, अथवा प्राणस्य नियन्त्रणम् इत्यपि उच्यते। अत्र प्राणायामः एव परः यस्य सः इति प्राणायामपरः, तत्र बहुव्रीहि समासः। अत्र अर्थः कः भवति? अत्र परशब्दस्य अर्थः श्रेष्ठः इति अर्थः तत्र भवति। इत्युक्ते यस्य प्राणायामः एव मुख्यः विषयः भवति, यत् मुख्यं कार्यं भवति, तादृशः प्राणायामपरः इति उच्यते। इत्युक्ते सः नित्यं प्राणायामं करोति इति अर्थः। अत्र प्राणायामशब्देन किं ज्ञायते? प्राणायाम अभ्यासेन तस्य चित्तशुद्धिः भवति। वस्तुतः यस्य चित्तशुद्धिः अस्ति इत्येव तत्र तात्पर्यम्। अतः प्राणायामपरसे सः नित्यं प्राणायामं करोति, सः नित्यं सर्वदा गीताध्ययनं करोति, तादृशस्य जनस्य किं भवति इति अत्र उच्यते। तदा क्रियते चेत् नैव सन्ति तस्य, तादृशस्य जनस्य एतानि न सन्ति। कानि न सन्ति? पापानि न भवन्ति। सः यत्किमपि कार्यं करोतु तस्य पापं न भवति, पापानि न भवन्ति। पुनः पूर्वजन्म कृतानि च न भवन्ति। अतः पूर्वजन्मनि कृतानि पापानि पुण्यानि न भवन्ति। अत्र वस्तुतः तत्र पुण्यानि अपि तत्र योजनीयानि भवन्ति। तत् किमर्थम् इति अग्रे ज्ञास्यामः। अतः यः गीताध्ययनं करोति, यः तु प्राणायामं नित्यं करोति, तस्य पापानि अस्मिन् जन्मनि पापानि न भवन्ति, तथा पूर्वजन्मनि कृतानि पापानि अपि न भवन्ति इति अस्य श्लोकस्य तात्पर्यं भवति। पुनः श्लोकः। गीताध्ययनशीलस्य प्राणायामपरस्य च नैव सन्ति हि पापानि पूर्वजन्मकृतानि च। अस्तु, अत्र प्रश्नाः सन्ति वा? पापानि इति तद् भिन्ना भवति। पूर्वजन्मकृतानि च इत्युक्ते अत्र पूर्वजन्मकृतानि इति अत्र विशेषणं नास्ति वा? पापानि यतः च अस्ति खलु। अस्तु, तदेव मम प्रश्नः। पूर्वजन्मकृतानि इत्युक्ते कानि कृतानि? पापानि पुण्यानि एव खलु? पापानि पुण्यानि, पुनः अस्मिन् जन्मनि क्रियमाणानि पापानि। अस्तु अस्तु, अस्मिन् जन्मनि पूर्वं जन्मनि अपि। Astu, thank you all for watching this video online. If there are any questions or clarifications, you can post them on the comment section below.
And if you are interested to join the live sessions and if you meet the prerequisites of the course, you can register for the course from the link in the description. If you like this video, please like and share this video with others. And धन्यवादः. वयं पुनः मिलिष्यामः.